padam bham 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 kata bham bham banayanam jaye shivam shankaram jaye shivam shankaram जातवेदसे सुनवा भजामा बनाते यतो निदहा दिवेदहा शनभर जलते जलिकाणि विश्वानाभे वसिन्दन्दुरिता जग्ने ता भगिनिवरणान्तमसा जनन्ते वैरोचने कर्मफले सुजिष्ठाम् दुर्गाम् शरणमहम् प्रपद्य जुतरजितरजे नमः अग्नेकम् पालयानभ्यो अस्मान् स्वस्ति मिलति दुर्गाणि विश्वा पुनश्च पृथिवी बहुला न उर्वे भवा दुर्गायतनयाय संयोः विश्वानि नो दुर्गः जातवेदर्सिन्धन्यकामादुरितादिपत्ये अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यभिता सनूना वृदनाधितगो सहमानमुग्रमग्निगोहेम परमा सदस्तात् सन परिषदते दुर्गाणि विश्वाक्षामद्येव अनिदुरिता जग्निः प्रत्थोऽसि कमेभ्य अध्वरे सुचना च होतानभ्यश्च सत्से स्वाञ्च आग्ने तनवम् विप्रय स्वास्मभ्यम् च भगवाय यस्व गोभिर्दुष्टभयुजो निषिक्तन्तवेन्द्रविष्णोरदुसञ्चरेव नागस्य पुष्टमपि सम्भशानो वैष्णवे लोकयमादयन्ताम् कात्यायनाय विदमहे कन्यकुमारि धीमहे तन्नो दुर्गिप्तज्योतयात् ॐ शान्ति शान्ति शान्तिः ॐ तच्छय्यो रावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्धञ्जि गातु भेषजम् छन्द अष्टोत्रिपदे सन्दतुष्पदे